बालर विद्युत बिंदु किरीटं तुंग कुचं नयन त्रय युक्तां स्मेर मुखें वरदां कुश पाशा भीति करां प्रभजे भुवनेशिं भीति करां प्रभजे भुवनेशिं। परमात्मानं प्रणम्य। साप्ताहिक विषयः सदाचारः सदाशिव्यः। यतो हि सदाचारः सदाशिव्यः श्रेयसे सुखाय च। सुखाय इत्युक्ते सति इहलौकिकं सुखं सदाचारेण प्राप्यते। श्रेयसे इत्युक्ते सति मोक्षपरकं भगवद्धाम्नः यत् सुखं तेन सुखेन सदाचारी सम्पन्नो भवति। अतः सदाचारस्सदाशिव्यः सुखाय निःश्रेयसे सुखाय च। सदाचारिणः कदापि नीतिमार्गं न परित्यजन्ति, नीतिमार्गं न परिलङ्घयन्ति, यतो हि ते सदाचारिणः। अत एव कथितं सदा सदाचाररताः भवन्ति कदापि धर्मं न परित्यजन्ति। महाजनः ज्ञानरताः सदैव न नीतिमार्गं परिलङ्घयन्ति, न नीतिमार्गं परिलङ्घयन्ति। सदाचारिणः सदा सर्वदा धर्मत्यागं, सदाचारिणः नीतित्यागं न कुर्वन्ति। ते धर्मं न त्यजन्ति, नीतिमार्गं न परित्यजन्ति, यतोहि तेषां जीवने सदा सर्वदा ते चिन्तयन्ति ओहो इत्थं न करणीयम्। अस्मान् भगवान् बहुधा पश्यति। भगवान् नरस्य यद्वृत्तं तद्वृत्तं परमात्मा धर्मः पश्यति। ते नीतिमार्गेण तदर्थं जीवन्ति, यतो हि सदाचारः निःश्रेयसे सुखाय च। सदा सर्वदा पश्यति इत्युक्ते सति कथं चेत् आदित्यचन्द्रावनिलोनलश्च द्यौर्भूमिरापो हृदयं यमश्च अहश्च रात्रिश्च उभे च सन्ध्ये धर्मो हि जानाति नरस्य वृत्तं, धर्मो हि जानाति नरस्य वृत्तं। सदा सर्वदा ते परमात्मनः अनुभूतिं कुर्वन्ति सदाचारिणः। सदाचारिणः तदेव विचिन्तयन्ति, अस्मत् सविधे एव परमात्मा अस्ति, अस्माकं सविधे एव भगवान् अस्ति, अस्माभिः सदा सर्वदा सदाचारस्य त्यागः न कर्तव्यः, अस्माभिः सदा सर्वदा सदाचारस्य पालनं करणीयम्। अयं तेषां स्वभावः, ते एनं स्वभावं कदापि न त्यजन्ति, यतोहि प्रकृति दुस्त्यजा। यथा व्याघ्रस्सेवति काननं सुगहनं सिंहो गुहां सेवते हंसः सेवति पद्मिनीं कुसुमितां
गुरुधरा श्मशानस्थलिं साधु सेवति साधुमेव सततं नीचोपि नीचं जनं या यस्य प्रकृतिस्वभावजनिता केनापि न त्यज्यते केनापि न त्यज्यते। यतो हि प्रकृति ही या यस्य प्रकृति स्वभाव जनिता सदाचारिणाम प्रकृतिरेव स्वभाव जनिता परमात्मा एवि ही बहुविधै ही तत्वांतर निहितः भूत्वा अस्मान् सर्वान् पश्यति। अस्माकं सविधे वर्तते परमात्मा, अस्माभि कदापि सदाचारस्य त्यागः न कर्तव्यः। इयं सदाचारिणां प्रकृतिः, सदाचारिणः तेषां स्वभावः, सदाचारिणः महात्मनः। वित्त्यत्यागः क्षमाशक्तौ दुःखे दैन्यविहीनता निर्दम्भता सदाचारे स्वभावोऽयं महात्मना। धनागमने सुपात्राय दानम् इति महत् सदाचारिणां महात्मनाम् अयं स्वभावः। शक्तिः चेत् तथापि क्षमादानं, दुःखे दीनाभावः, सदाचारे निर्दम्भत्वम्, एतानि सदा सर्वदा लक्षणानि सदाचारिणः धारयन्ति। अतः किमधिकं कथ्यते, किन्तु सदाचारस्तु सर्वथा श्रेयसे सुखाय सदाचारस्य त्यागः सदाचारिणः कुर्वन्ति एव न। अत एव कथितं धर्मः सदा सर्वदा पालनीयो भवति, सदाचारः सदा सर्वदा सुखाय भवति, सदाचारस्य त्यागः सदाचारिणः मरणेपि न कुर्वन्ति।